नमस्काराः मित्राणि। भूधातोः सर्वेषु लकारेषु रूपाणि साधितानि। उपसर्गयोगे यद् णत्वादिकं कार्यं तदपि व्याख्यातं सोदाहरणम्। उपसर्गयोगे धातूनां ते ते अर्थाः द्योत्यन्ते। उपसर्गाः तेषां तेषां धात्वर्थानां द्योतकाः सन्ति इत्यपि सोदाहरणं व्याख्यातं। भर्तृहरीय कारिकायाः उद्धरणपूर्वकम्। शास्त्रकारस्तु उदाहरणानि वक्ति। अधिकं चिन्तनं तु अस्माभिः स्वयमेव कर्तव्यम्। केषु केषु धातुषु केषां केषाम् उपसर्गाणां योजनेन के के अर्थाः द्योत्यन्ते इति अस्माभिः पुनः पुनः स्वयमेव चिन्तनीयम्। तेन अर्थविस्तारः हृदयङ्गतो भविष्यति। अत्र ग्रन्थे तु भूधातोः उदाहरणानि दत्तानि। प्रभवति, पराभवति, अनुभवति, संभवति, उद्भवति इत्यादीनि। भर्तृहरीयकारिकायां ह्रीधातोः कानिचित् उदाहरणानि दत्तानि। प्रहारः, आहारः, संहारः, विहारः, परिहारः इत्यादीनि। तत्र अन्येषाम् अपि उपसर्गाणां प्रयोगेण अन्ये अपि अर्थाः बोधयितुं शक्यन्ते। यथा परिहारादयः अर्थाः सन्ति तथैव तत्र ह्रीधातौ उप इति उपसर्गस्य प्रयोगेण उपहारः अर्थो भवति। अधि उपसर्गस्य प्रयोगेण अधिहारः, अनु उपसर्गस्य प्रयोगेण अनुहारः अनुहरणम्, प्रतिहारः प्रतिहरणम्, अध्याहारः अध्याहरणम्। एकस्यैव उपसर्गस्य धातोः पूर्वं प्रयोगो भवति इति न, द्वयोः अपि उपसर्गयोः सकृदेव प्रयोगो भवति। कुत्रचित् त्रयाणाम् अपि भवन्ति। यथा प्रत्याहार शब्दे प्रतिः आङ् एतौ द्वौ उपसर्गौ स्तः। व्याकरण शब्दे विः आङ् एतौ द्वौ उपसर्गौ स्तः। तेन क्रीधातोः अर्थः जायते वि आङ् इत्येतयोः उपसर्गयोः प्रयोगेण व्याकरणम्, साधुत्वानुशासनम्, शब्दव्युत्पादनम् व्याक्रियन्ते व्युत्पाद्यन्ते साधु शब्दाः येन शास्त्रेण तत् शास्त्रं नाम व्याकरणम्। तत्र धातुः स एव वर्तते क्रिय डुक्रियकरणे, किन्तु उपसर्गयोगवशात् तस्य अर्थः व्युत्पादनम् इति संजातः। एवमेव तस्मिन्नेव क्रियधातौ अनु उपसर्ग प्रयोगेण अनुहरणम्, उप उपसर्ग प्रयोगेण उपकरणम् उपकारः, अधिप्रयोगेण अधिकरणम् अधिकारः, आङ् प्रयोगेण आकरणम् आकारः, प्रप्रयोगेण प्रकरणम् प्रकारः, विप्रयोगेण विकरणम् विकारः। एवमेव तेषां तेषाम् उपसर्गाणां प्रयोगपूर्वकम् अर्थाः धातूनां चिन्तनीयाः। कस्मिन् उपसर्गे प्रयुक्ते सति कस्य धातोः के अर्थाः भवन्ति इति ऊहनीयं स्वयम् अस्माभिः।
तदा शब्दार्थानां विस्तरः हृदयंगतो भविष्यति। ईक्ष धातुः वर्तते ईक्ष दर्शने तत्रैव धातोः पश्यन्तु केषाम् उपसर्गाणां प्रयोगेण के अर्थाः भवन्ति। ईक्ष इत्यत्र परि उपसर्ग योगे परीक्षा परीक्षणम् अर्थो जायते, प्रति उपसर्ग योगे प्रतीक्षा अर्थो जायते, अप उपसर्ग योगे अपेक्षा, तत्रैव उप उपसर्ग योगे उपेक्षा, अधि उपसर्ग योगे अधीक्षणम, प्र उपसर्ग योगे प्रेक्षणम, निर उपसर्ग योगे निरीक्षणम एवं तत्तद उपसर्ग योगे ते ते अर्थाः प्रकटिताः भवन्ति इति निरन्तरं धात्वर्थानाम् ऊहः अस्माभिः विधातव्यः भवतु नाम। अग्रे सरामः। इदानीं ग्रन्थे द्वितीयो धातुः निर्दिष्टः एध धातुः एध वृद्धौ वृद्ध्यर्थकः अयं धातुः वर्तते। एध उपदेशे धातोः अन्त्यस्य अकारस्य इत् संज्ञा वर्तते। उपदेशे जनुनासिक इत्, स च अकारः अनुदात्तः अस्ति। कथं ज्ञायते? ग्रंथकारः स्वयमेव कथयति। कथन्ताः षट्त्रिंशत् अनुदात्तेतः। ग्रन्थेऽस्मिन् एद धातुम् आरभ्य कथ धातु पर्यन्तं षट्त्रिंशत् धातवः ये उच्यन्ते ते सर्वे अनुदात्तेतः सन्ति। अनुदात्तेत्वात् किं भवति? एभ्यः धातुभ्यः उत्पन्नानां लकाराणां स्थाने आत्मने पदसंज्ञकाः आदेशाः तादयः भवन्ति। तङानावात्मने पदम् इति तङः आत्मने पदसंज्ञा अस्ति, आनस्य आत्मने पदसंज्ञा अस्ति, ते आत्मने पदसंज्ञकाः लादेशाः भवन्ति, न परस्मैपदसंज्ञकाः तिवादयः। भूधातुस्तु नास्ति अनुदात्तेत्, न स्वरिदेत्, न ङित् नापि ङित्। तस्मात् भूधातोः शेषात् कर्तरि परस्मैपदम् इत्यनेन परस्मैपदसंज्ञकाः आदेशाः लकारस्य स्थाने संजाताः। अयम् एध धातुः अनुदात्तेत् वर्तते, अतः अनुदात्तेत्वात् अनुदात्तङित आत्मनेपदम् इत्यनेन सूत्रेण लकाराणां लडादीनां सर्वेषां स्थाने तादयः आदेशाः भविष्यन्ति। प्रथम पुरुषे त आतां च, मध्यम पुरुषे थास आतां ध्वम्, उत्तम पुरुषे इड् वहि महिं। एते आदेशाः क्रमेण एकवचने द्विवचने बहुवचने च भविष्यन्ति। इदानीं एद धातोः लट् लकारस्य प्रक्रिया अवगन्तव्या। एद धातोः वर्तमान काले कर्तरि अर्थे वर्तमाने लट् इति सूत्रेण लट् लकारो भवति। वृद्ध्यर्थकात् वर्तमान कालिक क्रियावाचकात् एद धातोः लट् लकारः आगच्छति। इत्संज्ञायां सत्यां तत्र ल इति अवशिष्यते। एध ल इति जातम्। अनुदात्तङित आत्मने पदम् इत्यनेन एध धातोः अनुदात्तेत्वात्
तस्मात् परस्य लस्य स्थाने तिप्तस्जि सिप्तस्थमिबश्मस् तातां ज तासातां ध्व मिड्बहि महिं इति सूत्रेण प्रथमादिषु त्रिषु पुरुषेषु एकवचनादिषु त्रिषु वचनेषु क्रमेण आत्मनेपद संज्ञकाः तादयः आदेशाः भवन्ति। प्रथम पुरुष एकवचने लस्य स्थाने त, प्रथम पुरुष द्विवचने लस्य स्थाने आताम, प्रथम पुरुष बहुवचने लस्य स्थाने झा, मध्यम पुरुषैक वचने लस्य स्थाने थास, द्विवचने आथाम, बहुवचने ध्वम, उत्तम पुरुषैक वचने इट, द्विवचने वही, बहुवचने महिं एते आदेशाः भवन्ति। एतेषु आदेशेषु सत्सु रूपं जातम् एध त एध आताम एध झ एध थास एध आथाम एध ध्वम एड ई एड वहि एड महि महिंगाकार संज्ञा वर्तते। आताम आथाम ध्वम एतेषु मकारस्य संज्ञा नास्ति इति पूर्वं व्याख्यातम्। एवमेव थासः सकारस्य संज्ञा नास्ति। तादीनां सार्वधातुक संज्ञा भवति। यतोहि कर्तरि विहितः अस्ति प्रत्ययः। तिंशित् सार्वधातुकं तिङ्त्वात् तादीनां सार्वधातुक संज्ञा अस्ति। कर्तरि विहितत्वाच्च कर्तरि शप इत्यनेन शप विकरणो भवति। धातोः प्रत्ययस्य च तादेः मध्ये विकरण रूपेण शप प्रत्ययः उपस्थितो भवति। शप अनुबंध लोपे अकारः अवशिष्यते। तर्हि रूपं जातम् एध त एध आताम एध झ एध थास एध आथाम एध ध्वम एध ई एध वहि एध महि। अनन्तरम् अग्रिमं कार्यं वक्तव्यं तदुच्यते टित आत्मनेपदानां टेरे। टितः आत्मनेपदानां टेः ए इति पदचतुष्टयं वर्तते। टेरे इत्यत्र पदद्वयं, टेः इति एकं पदम्, ए इति द्वितीयं पदम्। अर्थः अस्ति टितो लस्य आत्मनेपदानां टेः एत्वं स्यात्। लस्य इत्यस्य अनुवृत्तिरस्ति, टितः इति तस्य विशेषणं वर्तते, अतः अर्थो जायते टित् यो लकारः तस्य। टितः लकाराः सन्ति लट् लिट् लुट् लृट् लेट् लोट् एतेषां लकाराणाम् इति अर्थः सञ्जातः। टितो लस्य टित् यो लकारः तस्य लकारस्य स्थाने आदेशाः ये आत्मनेपद संज्ञकाः प्रत्ययाः तादयः। तंग तंग प्रत्याहार बोध्या न तो आन। अत्र आत्मनेपद शब्देन आनस्य ग्रहणं नास्ति इति भाष्यादौ व्याख्यातमस्ति इति स्मरणीयम्। तेषां प्रत्ययानां यः टिः टिसंज्ञकः वर्णः वर्ण समुदायो वा टिसंज्ञा विधीयते केन सूत्रेण। कः अर्थः वर्तते सूत्रस्य? अचां मध्ये यः अन्त्यः स आदिर्यस्य तत् टिसंज्ञं स्यात्। यथा एध त इत्यत्र टित् लकारः लट् लकारः तस्य स्थाने आदिष्टः
आत्मनेपद संज्ञकः प्रत्ययः त प्रत्ययः तस्य त प्रत्ययस्य यः टिः कः त इत्यत्र टिः कः अन्त्यः अकारः कथं स अकारः टिः अचां मध्ये यः अन्त्यः त शब्दे कति सन्ति अचः एक एव अच वर्तते अकारः तेषां मध्ये अन्त्यः कः स एव अकारः व्यपदेशिवद् भावेन देवदत्तस्य एक एव पुत्रः स एव ज्येष्ठः स एव मध्यमः स एव कनिष्ठः अतएव अत्र एक एव अच वर्तते स एव अन्त्यः स एव आदिः स एव मध्यमः अचां मध्ये अन्त्यः अच अकारः सः अकारः आदिः यस्य सः कस्य आदिः यदि तस्मात् परः कश्चन वर्णः स्यात् तदा तद वर्ण सहित समुदायस्य सः आदिः स्यात् अत्र तु अकारात् परः कश्चन वर्णो नास्ति अतः व्यपदेशिवद् भावेन स एव अकारः आदिः अवयवः स एव अकारः अवयवी वर्ण समुदायः अतः स एव आदिः सः अकारः अचां मध्ये अन्त्यः अपि वर्तते स एव अकारः समुदायस्य मनः कल्पितस्य बुद्धि प्रकल्पितस्य वर्ण समुदायस्य आदिरपि वर्तते व्यपदेशिवद् भावेन तादृशस्य अ इत्यस्य भवति ति संज्ञा यत्र परः अन्यः वर्णः भवति तदा समुदायस्य आदिर्भवति व्यपदेशिवद् भावं विनैव यथा आताम् इति द्विवचने आतां प्रत्यये सन्ति अचः कति अचः सन्ति तत्र आकारद्वयम् एकः आदिः आकारः अपरः तकारोत्तरः आकारः अचां मध्ये यः अन्त्यः कः तकारोत्तरः आकारः स आकारः आदिः यस्य कस्य आदिः नहीं आम इत्यस्य आदिः छात्राः अत्रैव भ्रमे पतन्ति नहीं भवन्तः एव अपितु अस्माभिः स्वकीये जीवने यावत् जीवनम् अध्यापन काले छात्राणां मुखेभ्यः तथैव श्रुतम् आदिः कस्य मकारस्य आदिः नहीं मकारस्य पूर्वः वर्तते अत्र आदि शब्देन प्रथमावयवो ग्राह्यः सः आदिः यस्य कस्य आदिः आम इत्यस्य आदिः आम इति समुदायः तस्य आदिः अवयवः आकारः अन्त्यः अवयवः मकारः ति संज्ञा सूत्रं कथयति अचां मध्ये यः अन्त्यः आताम् इत्यत्र तकारवोत्तरवर्ती आकारः स आकारः आदिः यस्य कस्य आम इत्यस्य तत् आम इति स्वरूपं ति संज्ञं भवति आताम् इत्यत्र आम इत्यस्य भवति ति संज्ञा यदि भवद्भिः अर्थः क्रियते मकारस्य आदिः आकारः तदा कस्य ति संज्ञा स्यात् मकारस्य मकारस्य ति संज्ञा न भवति आम इत्यस्य भवति तो शब्दे अन्त्यस्य अकारस्य ति संज्ञा अस्ति अतः तस्य टेः स्थाने किं भवति टित आत्मने पदानां टेरे इति सूत्रेण एकारादेशो भवति त इत्यत्र यः अन्त्यः अकारः तस्य अकारस्य स्थाने एकारः संजातः तदा किं रूपं जातम् एधते सिद्धं रूपम् एधते द्विवचने एध आताम् इत्यवस्थायां टित आत्मने पदानां टेरे अनेन सूत्रेण आताम् इत्यस्य टेः आमः स्थाने एकारादेशे कृते किं रूपं जातम् एध
आते अत्र अग्रिम प्रक्रिया उच्यते। एध आते इत्यत्र रूपसिद्ध्यर्थम प्रथमम आताम इति प्रत्ययस्य ङिद्बद् भावो विधेयः। तदनन्तरं तदवयवस्य आकारस्य स्थाने इयादेशो भविष्यति। इयादेशार्थं प्रथमं प्रत्ययस्य ङिद्बद् भावो विधीयते। सूत्रमस्ति सार्वधातुकमपित् अपित् सार्वधातुकं ङिद्वत् स्यात्। सूत्रे पदद्वयं तु वर्तते, सार्वधातुकम् अपित् अपित् इति विशेषणं, सार्वधातुकम् इति विशेष्यम्। अपित् यत् सार्वधातुकम्, अपित् पित् भिन्नम्, प इति यस्य स पित्, न पित् इति अपित्, अपित् यत् सार्वधातुकम् अर्थात् पित् भिन्नं यत् सार्वधातुकम्, तत् किं भवति? ङिद्वत् भवति। ङित् इति पदम् अनुवृत्तं वर्तते अत्र गां कुटादिभ्यो ङित् इति सूत्रात्। ङित् अर्थात् ङिद्वत्। स्वयं तो ङित् नास्ति, अतिदेशेन अयं ङित् भवति, अतः ङित् इत्यस्य अर्थो भवति ङिद्वत्। कः भवति ङिद्वत्? पित् भिन्नः सार्वधातुक संज्ञक प्रत्ययः ङिद्वत् भवति। यद्यपि ङित् नास्ति तथापि ङित् प्रयुक्तं कार्यं तस्य भवति। अनेन सूत्रेण अत्र आताम् इति यः प्रत्ययः सः पित् भिन्नः वर्तते। कोऽपि पित् नास्ति आत्मनेपदेषु प्रत्ययेषु। परस्मैपदेषु टिप् सिप् मिप् एते त्रयः पितः सन्ति, तत्रापि अन्ये सर्वे अपितः एव सन्ति। आत्मनेपदिषु कोऽपि पित् नास्ति, सर्वे अपितः एव सन्ति। पित् भिन्नं यत् सार्वधातुकं तदस्ति आताम्। तस्य आम् इत्यस्य एत्वे कृतेपि सः आताम् एव वर्तते। एकदेश विकृत मनन्यवत्। पित् भिन्नं यत् सार्वधातुकं तदस्ति आताम्, तस्य यः आकारः आदिः आकारः, तस्य आकारस्य इयादेशो भविष्यति। केन? आतो ङितः इति सूत्रेण। आतामः ङिद्वद् भावे कृते सति आतो ङितः इति सूत्रेण आते इत्यत्र यः आकारः प्रत्ययस्य आदिः, तस्य आकारस्य स्थाने इयादेशो भविष्यति। कः अर्थः आतो ङितः इति सूत्रस्य? अत्र आतो ङितः इति सूत्रे अतो येयः इति सूत्रात् या इति पदं विहाय त्यक्त्वा अन्ये द्वे पदे अनुवर्तनीये। अतः इति पदम् अनुवर्तनीयम्, इयः इति पदं च अनुवर्तनीयम्। अतः इत्यत्र पंचमी वर्तते। अतः अर्थो भवति अतः परस्य। प्रकरणम् अस्ति अथ तस्मात् अतः, अतः ह्रस्वात् अकारात् परस्य ङितः ङिताम् आकारस्य। ङितः अर्थात् ङितः ये प्रत्ययाः सन्ति तेषां। ङितः इत्यत्र षष्ठेकवचनं वर्तते। ङितः अर्थात् ङिद्वतां प्रत्ययानां, ङिद्वत्वं येषां विहितं तेषां प्रत्ययानां। अतः परेषां ङित् संज्ञकानां प्रत्ययानां किं भवति? आकारस्य इय आदेशो भवति। आकारस्य इय स्यात्। एवं सूत्रार्थो वर्तते। यथा अतो ययः इति सूत्रेण हिङि या इत्यस्य इयादेशो भवति, तथा अत्र अतः परस्य ङिताम् आकारस्य इयादेशो भवति। एध आते इति रूपं वर्तते।
तत्र एध इत्यत्र यः शपः अकारः सः ह्रस्वः वर्तते, तस्मात् परः ङित् प्रत्ययः अस्ति आतां, तस्य अवयवः आदिः आकारः, तस्य आकारस्य इ आदेशो भवति। आतुङितः इति सूत्रेण इ आदेशे कृते किं रूपं जातम्? एध इय, एध इय ते, आते इत्यत्र आकारस्य स्थाने इ आदेशो जातः, अतः रूपं जातम् एध इय ते। यकारस्य लोपो व्योर्बलि इति लोपः, एध इते, एध इत्यत्र यः अकारः शपः अकारः, तस्य अकारस्य इकारस्य च स्थाने आद्गुणः इति गुणे कृते रूपं जातम् एधे ते, सिद्धं रूपं। प्रथम पुरुष द्विवचने एधेते इति रूपं सिद्धम्। एवं बहुवचने एधन्ते, अत्र विशिष्टा काचित् क्रिया नास्ति। एध धातोः लटि प्रथम पुरुष बहुवचने झादेशे एध, एध झ, झस्य सार्वधातुकत्वात् कर्तरि शप इति शपि अनुबंध लोपे एध अझ, झस्य ज्वन्तः इति अन्तादेशे एध अन्त, अन्त इत्यस्य टेः अन्त्यस्य अकारस्य स्थाने टित आत्मनेपदानां टेरे इति सूत्रेण एकारादेशे एध अन्ते, एध इत्यस्य अकारस्य अन्ते इत्यस्य च अकारस्य सवर्ण दीर्घं बाधित्वा अतो गुणे इति पररूपे अकारादेशे एधन्ते इति रूपं सिद्धम्। एवं प्रथम पुरुषस्य त्रिषु वचनेषु क्रमशः एधते, एधेते, एधन्ते इति रूपाणि सिद्धानि। इदानीं मध्यम पुरुषैक वचने थास् प्रत्यये एध थास् इत्यत्र थासः सार्वधातुकत्वात् शपि एध थास् इत्यवस्थायां थासः स्थाने से आदेशो विधीयते अनेन सूत्रेण थासः से। टितो लस्य थासः से स्यात्। टितो ये लकाराः तेषां लकाराणां आदेशः यः थास् मध्यम पुरुषैक वचनम तस्य थासः प्रत्ययस्य स्थाने से इति आदेशो भवति। इतः लकाराः सन्ति लडादयः षट्, तेषु लकारेषु मध्यम पुरुषैक वचनस्य थासः स्थाने से आदेशो भवति, ङित्सु लकारेषु न भवति। टितोलस्य थासः से स्यात्, अतः मध्यम पुरुषैक वचने रूपं जातम् एधसे। एध धातोः लटि मध्यम पुरुषैक वचने थास आदेशे एध थास कर्तरि शप इति शपि एध अथास, थासः स्थाने थासः से इति से आदेशः रूपं जातम् एधसे। मध्यम पुरुष द्विवचने एधेथे यथा प्रथम पुरुष द्विवचने आताम इत्यत्र सैव प्रक्रिया मध्यम पुरुष द्विवचने वर्तते, किमपि अंतरं नास्ति। एध धातोः मध्यम पुरुष द्विवचने लटः स्थाने आथाम आदेशे एध आथाम, शपि प्रत्यये एध अ आथाम, आथाम इत्यस्य टेः आम इत्यस्य स्थाने टित आत्मनेपदानां टेरे इति एत्वे एध अ आथे, सार्वधातुकमपित् इत्यनेन ङिद्वद् भावेन तस्य आदेः आकारस्य आतो ङितः इति आदेशे यकारस्य लोपो व्योर्बलि इति लोपे अकारे कारयोः गुणे एकारे एधे थे इति रूपम्। बहुवचने कश्चित् विशेषो नास्ति। एद् धातोः लटः स्थाने मध्यम पुरुष बहुवचने ध्वमादेशे कर्तरि शप इति शपि एध अध्वम्, अध्वमः यः टिः अम् इति तस्य स्थाने टित आत्मनेपदानां टेरे इति
एत्वे कृते एधद्वे इति रूपम्। उत्तम पुरुष एक वचने इति, एध ई कर्तरि शप इति शपि, एध अ ई इकारस्य स्थाने एत्वे, अत्र प्रत्ययः इकारः, तत्र अच् स एव इकारः, सः आदिः यस्य कस्य स्वस्यैव, तस्य इकारस्य ति संज्ञा अस्ति, अतः तस्य इकारस्य स्थाने एत्वं भवति। इकारस्य एत्वे एकारे कृते एध अ ए अनयोः स्थाने वृद्धौ प्राप्तायां तां वृद्धिं बाधित्वा अतो गुणे इति पररूपे। अपदान्तात् अकारात् गुणे परतः, अपदान्तः अकारः शपः अकारः, तस्मात् परः गुणः एकारः, तस्मिन् परे पूर्वपरयोः स्थाने पररूपम् एकादेशः एकारो भवति, अतः रूपं जायते एधे। द्विवचने बहि प्रत्यये, बहुवचने महि प्रत्यये, तत्र ङकारः इत्संज्ञकः वर्तते, प्रत्याहारार्थं नकारस्य इत्संज्ञा अस्ति, तिङ् प्रत्याहारः तङ् प्रत्याहारश्च भवति तेन। तस्मिन् परे बहि प्रत्यये परे च महि प्रत्यये परे च कर्तरि शप इति शपि एध वहि एध महि तयोः प्रत्यययोः टे इकारस्य स्थाने पिता आत्मनेपदानां टेरे इति एकारादेशे एध वहे एध महे इत्यत्र एध इति अकारस्य अतो दीर्घो यहि इत्यनेन यहि आदौ प्रत्यये परे अदन्ताङ्गस्य दीर्घो भवति। यहि आदिः सार्वधातुकः प्रत्ययः अस्ति वहिः महि, यथा परस्मैपदे वस् मस् तथैव अत्र आत्मनेपदे वहिः महिः, तस्मिन् परे एध इत्यस्य अकारस्य दीर्घः एधावहे एधामहे इति रूपं सिद्धम्। एवं च एधातोः लटि आत्मनेपदे एधते एधेते एधन्ते एधशे एधेथे एधध्वे एधे एधावहे एधामहे इत्येतानि रूपाणि सिद्धानि जातानि। अत्रैव पाठविरामो भवति। ओम शांति शांति शांति।